अभिवादये। अयमहमस्मि तेजप्रकाशः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुख वार्ताः। उच्चतम न्यायालये SIR इत्यस्य प्रकरणे विशिष्य वादश्रवणम्। मुख्य न्यायमूर्तिः सूर्यकान्तः न्यायमूर्तिः जयमाल्या बागची इत्यनयोः पीठं करिष्यति वादनिर्णयम्। कर्णाटक प्रशासने राजनीतिक परिवर्तन संकेताः। मुख्यमंत्री सिद्धारमैया प्रदातुं शक्नोति स्वत्यागपत्रम्। DK शिवकुमारः संभवति भावी मुख्यमंत्री। इस्राएल इत्येतस्य दक्षिणी लेबनान इत्यत्र हिजबुल्लाह इत्यस्य स्थानेषु वायवीय समाक्रमणानि। युद्धविरामम् अग्रे पुनः सारणाय घोषणायाः पश्चात् अपि उभयोः पक्षयोः प्रवर्तमानः अस्ति संघर्षः। मध्योत्तर-पश्चिमवर्ति भारते आगामिभ्यः 3-4 दिवसेभ्यः निदाघलहरी सञ्चेतना अस्ति प्रवर्तिता। पूर्वोत्तर भारते अपि 2-3 दिवसाभ्याम् अस्ति निदाघलहरी स्थितिः प्रवर्तमाना। ऋतुविज्ञान विभागेन प्रवर्तिता अस्ति सञ्चेतना। अधस्त्रयोविंशति एशियन मल्लयुद्ध प्रतियोगितायां भारतस्य भद्रतरं प्रदर्शनम्। कुमार मोहित चंद्रमोहन इत्येताभ्यां जितानि स्वर्णपदकानि। दीपकेन अधिकृतमस्ति तावत् रजतपदकम्। अथ वार्ताः विस्तरेण। सर्वोच्च न्यायालयः अद्य तासु याचिकासु स्वनिर्णयं श्रावयेत् यासु निर्वाचनायोगद्वारा मतदातृसूच्याः विशेष गहन पुनरीक्षण प्रक्रियायाः वैधतायै समाह्वानं प्रदत्तमस्ति। मुख्य न्यायाधीशस्य सूर्यकान्तस्य अथ न्यायाधीशस्य जयमाल्या बागची इत्येतस्य संयुक्तपीठः अस्मिन् विषये स्वनिर्णयं श्रावयेत्। भारतस्य अध्यक्षतायां विगतदिने नवदेहल्यां क्वाड समूहस्य विदेशमन्त्रिणाम् उपवेशनम् अभवत्। उपवेशने एतस्मिन् ऑस्ट्रेलिया देशस्य विदेशमन्त्री पेनी वोंग इत्यसौ, जापान देशस्य विदेशमन्त्री तोशिमित्सु मोटेगी इत्यसौ अथ संयुक्त राज्य अमेरिका देशस्य विदेशमन्त्री मार्को रूबियो इत्यसौ सम्मिलिताः अभवन्। उपवेशनावधौ विदेशमन्त्री डॉक्टर एस जयशंकरः हिंद प्रशांत क्षेत्रस्य रणनीतिक विश्वासस्य, सामुद्रिक सुरक्षायाः अथ सहयोगात्मक भावनायाः विकास विषये विचार विमर्शं कृतवान्। Stronger growth and realizing the promise of technologies. The Indo-Pacific has, in addition, its own particular concerns. This will require enhancing strategic confidence, ensuring maritime security, promoting economic choices, and fostering a deeper collaborative ethos. And that is best done by promoting trusted and transparent partnerships. केंद्रीय गृहमंत्री अमित शाह विगतदिने बीकानेर नगरे BSF अर्थात सीमा सुरक्षा बलस्य सांचू इत्याख्यं सीमास्थलं सम्प्राप्तवान्। तत्रासौ BSF इत्येतस्य शस्त्रवीथ्याः अवलोकनं कृतवान् अथ आधुनिकस्य ड्रोन इत्येतस्य यन्त्रस्य कार्यप्रणालीविषये सूचनां गृहीतवान्। अत्रावधौ अमित शाहः महिलाभ्यः 14 संख्याकानां बैरक इत्येतेषां सैन्यकर्मिणां परिसरस्यापि उद्घाटनं विहितवान्। असौ उक्तवान् यत् देशस्य सुरक्षायां महिलाः तीव्रबलेन समं कार्यं कुर्वन्त्यः सन्ति। मुझे कहते हुए आनंद है, बेटियों ने बेटों से 2 कदम आगे बढ़कर सुरक्षा में अपना योगदान दिया है। और जहां तक सुविधाओं का सवाल है, सैन्य 2030 तक सारी बेटियों के लिए हम सुविधा भी सुनिश्चित कर लेंगे। राजस्थान में 79 बैरक स्वीकृत हुए हैं लगभग 40 करोड़ के खर्चे से। उसमें से 67 बैरक आज जो 14 लोकार्पित हुए, इसके साथ
67 बैरक का काम समाप्त हो गया है। गृहमंत्री सिन्दूराभियाने बीएसएफ इत्येतस्य बलस्य शौर्यस्य अथ संकल्पशक्तेरपि प्रशंसां विहितवान्। तत्रासौ अकथयत् यत् बीएसएफ इत्येतेन दलेन न केवलं शत्रुपक्षाय कठोर प्रत्युत्तरं प्रदत्तमस्ति, प्रत्युत भारतस्य नागरिकेभ्यः तेषां सुरक्षार्थम् आश्वासनमपि प्रदत्तम् अस्ति। मैं बीएसएफ के जवानों का ऑपरेशन सिंदूर के दौरान जो प्रदर्शन रहा उसकी भी भूरी भूरी प्रशंसा करना चाहता हूं। हर जगह पे जहां मोर्चा संभाला था बीएसएफ ने, वो डट कर रहे, न केवल डट कर रहे, सीमांत जिलों के नागरिकों का हौसला बनाए रखने में भी बीएसएफ ने बहुत बड़ा योगदान किया और जहां जरूरत पड़ी वहां पाकिस्तान को मुंह तोड़ जवाब देने का काम भी बीएसएफ के जवानों ने किया, जो आपकी हमेशा की परंपरा है। कर्णाटक राज्यस्य राजनीत्यां नेतृत्व परिवर्तनस्य सर्वाः शंकाः तीव्राः अभवन्। प्राप्त सूचनानुसारं राज्यस्य मुख्यमंत्री सिद्धारमैया त्यागपत्रं दातुं शक्नोति। तत्रैव डीके शिवकुमारः भावी मुख्यमंत्री संभवति। देशे परिवर्तमान जनसंख्या संतुलनस्य अवैध प्रवेशनस्य च प्रकरणे केंद्र प्रशासनेन महत्वपूर्णं पदम् उपन्यस्तमस्ति। प्रधानमंत्री नरेंद्र मोदिना 25-2020 अगस्त मासस्य 15 दिनांके या घोषणा विहिता आसीत्, ततः परम् अधुना केंद्र प्रशासनेन जनसंख्यायां संजातानाम् असामान्य परिवर्तनानां निरीक्षणाय उच्चस्तरीया समितिः संघटिता अस्ति। तावत् केंद्रीय गृहमंत्री उक्तवान् यत् असामान्य जनसंख्या परिवर्तनं देशस्य संप्रभुतायै, राष्ट्रीय सुरक्षायै, विधि व्यवस्थायै, सामाजिक संतुलनाय च गंभीरम् आह्वानमस्ति। अथापि न्यायमूर्तेः प्रकाश प्रभाकर नावलेकरस्य अध्यक्षतायां संघटिता एषा समितिः समस्तदेशे अवैध प्रवासैः अन्यैश्च सामान्य प्रकरणैः परिवर्तमानं विस्तरेण अध्ययनं करिष्यति। केंद्रीय वाणिज्योद्योग मंत्री पीयूष गोयलः कनाडा देशस्य 3 दिवसीय यात्रायाम् अस्ति। तावदसौ ओटावा इत्यत्र तत्रत्य प्रधानमन्त्रिणं मार्क कार्नी इत्यमुं मिलित्वा तस्मै प्रधानमंत्री नरेंद्र मोदी पक्षतः हार्दिक शुभकामनाः प्रकाशितवान्। मेलनावसरे उभयोः नेत्रोः मध्ये द्विपक्षीय सहयोगम् अतोपि दृढयितुं सकारात्मकीं चर्चां विहितवान्। मेलनक्रमे तत्रत्य प्रधानमन्त्रिणः सद्यस्तन भारतयात्रा सस्नेहं स्मृता, यया भारत कनाडा व्यापार सहभागित्वाय नवीनगत्यात्मविश्वासं प्रदत्तम्। अनेन सहैव मेलनावसरे नेतृद्वयेन भारत कनाडा व्यापकार्थिक सहभागित्व संधिम् अचिरेण पूर्णाय ऐकमत्यम् अभिव्यक्तम्। तत्र पीयूष गोयलः कनाडा देशस्य कृषि खाद्य मंत्रिणा हीथ मैकडोनाल्ड इत्यमुना सह समुपवेशनम् अथ तत्रत्य विदेशमंत्री पदासीनाम् अनीता आनंदं सम्मिल्य व्यापक चर्चां विहितवान्। केंद्रीय वित्तमंत्री पदासीना निर्मला सीतारामन इत्यसौ मुंबई नगरस्य भारतीय लघु उद्योग विकास बैंक इत्येतस्य वित्तकोषस्य स्थापना दिवस समारोहे सम्मिलिता अभवत्। कार्यक्रमे सूक्ष्म लघु मध्यमोद्यमानां वित्तीय समावेशने अथ देशस्य आर्थिक विकासे SIDBI इत्येतस्य भूमिकायां विशिष्टा चर्चा संजाता। कार्यक्रमे अस्मिन् वित्तीय क्षेत्रस्य नैके वरिष्ठाधिकारिणः, उद्योगजगतः प्रतिनिधयः अथ MSME इत्येतस्य विभागस्य सम्बद्धाः हितधारकाः सम्मिलिताः अभवन्। उज्जैन स्थितस्य महर्षि पाणिनि संस्कृत वैदिक विश्वविद्यालयस्य दिल्ली स्थितायाः देववाणी परिषदश्च संयुक्त तत्त्वावधाने राष्ट्रीय संस्कृत संस्थानस्य मानित विश्वविद्यालयस्य नवदेहल्याः कुलपतिचरस्य आचार्य राधा वल्लभ त्रिपाठिनः चतुष्पदी इति ग्रन्थस्य लोकार्पणपरस्य अथ परिचर्चा कार्यक्रमस्य आयोजनम् अभवत्। कार्यक्रमे मुख्यातिथित्वेन विक्रम विश्वविद्यालयस्य कुलपतिचरः प्रोफेसर बालकृष्णः शर्मा उपस्थितः। उक्तवान्
यत् आचार्य त्रिपाठिना अनेक रचनाः संरचिताः सन्ति। तत्रैव लेखकेन उक्तं यत् एतत् तदीयं सप्तमं काव्यसङ्कलनमस्ति। अथ कविता निर्माणम् आकस्मिकम् अव्याख्येयं च भवति। भारतीय ज्ञानपरम्परायाः ज्ञानस्य परं संवाहिका प्रमुखतया अस्ति गुरुकुलपरम्परा। तस्मिन् क्रमे मेरठ स्थिते गुरुकुलप्रभाताश्रमे सद्य एव प्रसिद्धं गंगा दशहरा इति पर्व समाश्रित्य यज्ञादिकार्यक्रमे गंगावतरणस्य उद्देश्यम् अभिव्यक्तम्। अथ तस्मात् दिवसादेव तदीय स्नातकपरिषदा 18 स्नातकसम्मेलनम् आयोजितम्। अथ तत्र राष्ट्रविमर्श इति विषयं समाश्रित्य समायोजिते कार्यक्रमे विश्वस्य अभ्युदयाय पञ्चपरिवर्तनानां महत्त्वम् अथ स्नातकानां च भूमिका प्रतिपादिता अभवत्। केन्द्रीयमन्त्रिणः शिवराज सिंह चौहानस्य प्रधानमन्त्री नरेन्द्र मोदी केन्द्रितस्य अपनापन इति नामक पुस्तकस्य लोकार्पणं नवदेहल्याम् अभवत्। अस्मिन् अवसरे प्रधानमन्त्री नरेन्द्र मोदिना सह स्वदशकाधिककालीनाः अनुभवाः सम्बन्धाश्च प्रकाशिताः अभवन्। नवदेहल्यां स्थिते पूसा सभागारे आयोजिते अस्मिन् कार्यक्रमे पूर्व प्रधानमन्त्री HD देवगौडा, पूर्वः उपराष्ट्रपतिः M वेंकैया नायडू अथ अनेके गणमान्यजनाः उपस्थिताः आसन्। कार्यक्रमं सम्बोधयता केन्द्रीयमन्त्री शिवराज सिंहेन उक्तं यत् अपनापन इति नामकं पुस्तकं केवलं केनापि नेत्रा सह व्यतीतानां क्षणानां संग्रहमात्रं नास्ति, अपि तु तेषां मूल्यानां दर्पणम् अस्ति, यानि राष्ट्रं नवीनोच्चताभ्यः नेतुं सामर्थ्यं धारयन्ति। श्रीलङ्कादेशे षण्मासाभ्यन्तरे एव भारतीयसेनया ऐतिहासिकं पुनर्निर्माणकार्यं सफलतया सम्पन्नम्। दित्वाः नाम्ना चक्रवातेन विनष्टेषु श्रीलङ्कादेशस्य अनेकेषु प्रदेशेषु भारतीयसेनायाः इंजीनियरिंग टास्क फोर्स अर्थात् अभियान्त्रिकी कार्यदलम् अभियानं सागरबन्धुम् अचालयत्। 48 सैनिकानाम् अनेन भारतीयदलेन श्रीलङ्कादेशे आवश्यकाधार संरचनानां दूरसञ्चारजालस्य च पुनः स्थापनस्य दुष्करं कार्यं सम्पन्नम्। लेफ्टिनेंट कर्नल इत्योपाधिमतः अनुज सिंहस्य नेतृत्वे भारतीयसेनायाः सैनिकाः 7 बेली इति सेतून् पुनः सञ्चालितवन्तः। अधुना भारतीयसेनायाः अभियान्त्रिकी कार्यदलं षण्मासानन्तरं स्वदेशं प्रत्यागतम् अस्ति। ऋतुविज्ञान विभागेन मध्योत्तर पश्चिमवर्तिनि भारते आगामिभ्यः 3-4 दिवसेभ्यः निदाघलहर्याः सञ्चेतना प्रकाशिता अस्ति। तावत् पूर्वोत्तर भारते अपि 2-3 दिवसाभ्यां निदाघलहर्याः स्थितिः प्रवर्तमाना तिष्ठेत् इति आशङ्क्यमानम्। इस्राएल इत्येतस्य देशस्य दक्षिणवर्ती लेबनान इति क्षेत्रे हिजबुल्ला इत्येतस्य आतङ्कि संघटनस्य विविधस्थानेषु वायवीय समाक्रमणानि जातानि सन्ति। आक्रमणेषु 31 जनानां मृत्युरभवत्, अपरत्र 40 जनाः व्रणिताः। युद्धविराममग्रे पुनः सारणाय घोषणायाः पश्चात् अपि उभयोः पक्षयोः संघर्षः प्रवर्तमानः अस्ति। त्रयोविंशत्यधिकवर्षीयाणाम् एशियावर्ती मल्लयुद्ध प्रतियोगितायां भारतीय मल्लयोद्धिनां भद्रतरं प्रदर्शनं सततं जायमानमस्ति। कुमार मोहित, चंद्रमोहन इत्येताभ्यां स्वर्णपदकानि जितानि सन्ति। तत्रैव दीपकेन अपि रजतपदम् अधिकृतम् अस्ति। अधुना वार्ता संस्करणम् इदं सम्पद्यते। अभिनवाभिर्वार्ताभिः सह वयं पुनरुपस्थास्यामः। तावत् मङ्गलं भूयात्।